अथ इदानीम् एव शब्दस्य अर्थः उच्यते। एवेति निपातः तस्य अर्थः। एव शब्दस्य अर्थो अवधारणम् असम्भवश्च। एवेज नियोगे इति वार्तिके नियोगो अवधारणं तदभावो असम्भवः इति कय्यडोक्तेः। अनयोरर्थयोः एव शब्दो द्योतकः। अत एव तं विनापि तदर्थप्रतीतिः। सर्वं वाक्यं सावधारणम् इति वृत्तोक्तं सङ्गच्छते। लवणमेवासौ भुङ्क्ते इत्यादौ प्राचुर्यार्थस्य, खड एव प्रसिद्धः इत्यादौ अप्यर्थस्य, क्वेव भोक्ष्यसे इत्यादौ असम्भवार्थस्य च तस्य सत्वम् इति आलङ्कारिकाः। एव शब्दस्य अर्थो अवधारणम् असम्भवः च। असम्भवः अवधारणं च एव शब्दस्य अर्थः। एवं कुत्र उक्तं, किं तत्र प्रमाणम् इति चेत् एवेज अनियोगे इति वार्तिके नियोगो अवधारणं तदभावो असम्भवः इति कय्यडोक्तेः। नियोगो एवेज अनियोगे, तत्र अनियोगे एव शब्दे परे पररूपं विधीयते। क्व एव इति स्थिते क्वेव इति रूपसिद्ध्यर्थं तत्र एवेज अनियोगे इति सूत्रेण पररूपं विधीयते। तत्र अनियोगशब्दस्य अर्थः कः इति जिज्ञासायां तत्र उक्तं नियोगो अवधारणं तस्य अभावः असम्भवः इति। नियोगः न नियोगः अनियोगः। एवेज अनियोगे, अनियोगे गम्यमाने, अनियोगे अर्थे गम्यमाने एव शब्दे परे पररूपं विधीयते। अनियोग न नियोगः अनियोगः। एवञ्च अनियोगशब्दस्य को अर्थः इति चेत् असम्भवः इत्युक्तं तत्र कय्यडेन। नियोगः अवधारणं तद अभावः अनियोगः असम्भवः इति। अदेव क्वेव भोक्ष्यसे इत्यत्र कुत्र भोक्ष्यसे, भोजनार्थं स्थानं न उपलभ्यते, भोजनमेव न स्यात् इत्यादिरेव असम्भवार्थः एव तत्र प्रतीयते इत्युक्तम्। एवं नियोग एव शब्दस्य नियोगः असम्भवश्च अर्थः। अनयोः अर्थयोः एव शब्दो द्योतकः। एव शब्दस्य निपातः द्योतकः इति पूर्वमेव उक्तम्। अतः उच्यते अनयोरर्थयोः नियोगः अवधारणम् एवं असम्भवः, अवधारणम् असम्भवः इति द्वयोरर्थयोः एव शब्दः द्योतकः। द्योतकत्वस्य किं प्रयोजनम् इति चेत् अतएव तं विनापि तदर्थबोधः। द्योतकत्वात् तं विनापि, तं शब्दं विनापि, एव शब्दं विनापि तदर्थबोधः जायते। तदुक्तं भाष्यकारेण। यत् सन्ति एकपदान्यप्यवधारणानि इति। तथा हि सिद्धे शब्दार्थसम्बन्धे लोकदोऽर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इति वार्तिकव्याख्यान अवसरे सिद्धे शब्दार्थसम्बन्धे इत्युक्तौ सिद्ध शब्दे अर्थे तयोः सम्बन्धे च सिद्धे इति व्याख्यानं कृतं। शब्दे अर्थे तयोः सम्बन्धे च सिद्धे इति व्याख्यानं कृतं। तत्र सिद्धशब्दस्य को अर्थः, सिद्धशब्दः कः पदार्थः इति आकाङ्क्षायां भाष्यकारेण उक्तं नित्यपर्यायवाची सिद्धशब्दः इति। नित्यपर्यायवाची सिद्धशब्दः इति भाष्यकारेण उक्तम्। कथं ज्ञायते नित्यपर्यायवाची सिद्धशब्दः इत्याकाङ्क्षायाम् उक्तम् एकपदान्यप्यवधारणानि अभक्षो वायुभक्षः इति। अप एव भक्षयति, वायुमेव भक्षयति इत्यर्थः गम्यते इति। तथा च एकपदान्यप्यवधारणानि,
इति एकपदशब्दस्य एव शब्दरहितम् इत्यर्थः। एव शब्दरहितम् आप एव इति वक्तव्ये एव शब्दं विहाय आप इत्येव उच्यते, अभक्षः इत्येव उच्यते। एवं च एकपदशब्दस्य एव शब्दं विना प्रयुज्यमानशब्द इत्यर्थः। आप एव भक्षयति इत्यर्थसिद्ध्यर्थम् अभक्षः इत्युच्यते। अभक्षणं विना केनापि जीवितं न शक्यते। अतः अभक्षः इत्युक्तौ कीदृशार्थः सिद्ध्यति? अप एव भक्षयति इत्यर्थः सिद्ध्यति। तथा च अभक्षः इत्युक्तौ अप एव भक्षयति इति अवधारणं गम्यते। वायुभक्षः इत्युक्तौ वायुमेव भक्षयति इति अवधारणं गम्यते। एवं च एव शब्दस्य अवधारणार्थे विद्यमानस्य अवधारणद्योतकस्य अस्य एव शब्दस्य प्रयोगं विनापि कीदृशार्थः सिद्ध्यति? अवधारणरूप अर्थः सिद्ध्यति। अप एव भक्षयति इत्यादि। तदेव उक्तं द्योतकत्वात् तद् शब्दं विनापि एव शब्दं विनापि अभक्षो वायुभक्षः इत्यादौ कीदृशार्थः सिद्ध्यति? एवकारस्यापि अर्थः सिद्ध्यति, एव सहितस्यापि अर्थः सिद्ध्यति। अप एव वायुमेव इत्यादि तदर्थ प्रतीतिः। सर्वं वाक्यं सावधारणं। सर्वं वाक्यम् इत्यस्य एव शब्दखटितम् एव शब्द अखटितं च वाक्यं। सर्वं वाक्यं, सर्वं वाक्यम् इत्यस्य न सर्वं वाक्यमिति न अर्थः। एव शब्दखटितं वाक्यम् एव शब्द अखटितं वाक्यं च। सर्वं वाक्यं सावधारणम्। अवधारणं सर्वत्रापि उभयत्रापि वर्तते इति वृत्तोक्तं सङ्गच्छते। अर्थान्तरमपि वर्तते एव शब्दस्य इत्युच्यते। इदानीम् उक्तं नियोगः अवधारणम्। अवधारणमित्यर्थः वर्तते। पुनः अनियोगः असम्भवः। असम्भवः इत्यर्थोऽपि वर्तते। अवधारणम् असम्भवः इत्यर्थद्वयं एवेति निपातस्य विद्यते। एतयोरर्थयोः एवेति निपातः द्योतकः इत्युक्तम्। अन्योप्यर्थः वर्तते। आलङ्कारिकैः अर्थभेदः तत्र स्वीक्रियते इत्युच्यते। लवणमेव असौ भुङ्क्ते इत्यादौ प्राचुर्यार्थकस्य। लवणमेव असौ भुङ्क्ते इत्युच्यते। लवणमेव भुङ्क्ते, लवणमेव भुज्यते। केवललवणस्य भक्षणं न केनापि क्रियते। लवणस्य भोजनं, लवणमात्रस्य भोजनं न केनापि क्रियते। एवं च लवणमेव भुङ्क्ते इत्युक्तौ तत्र एव शब्दस्य प्राचुर्यार्थद्योतकत्वं। प्राचुर्येण लवणभक्षकः अयं प्राचुर्येण लवणं भक्षयति इत्यर्थसिद्ध्यर्थं लवणमेव आसौ भुङ्क्ते इति प्रयोगः। तथा च तत्र एव शब्दस्य प्राचुर्यार्थकत्वं वर्तते। पुनः खड एव प्रसिद्धः। खड एव प्रसिद्धः इति वक्तुं न शक्यते। सर्वेपि पदार्थाः प्रसिद्धाः एव भवन्ति। एवञ्च खड एव प्रसिद्धः इत्युक्तौ एव इति न युज्यते। तथा च कः अर्थः? खडोपि प्रसिद्धः। अन्ये पदार्थाः प्रसिद्धाः, अत्र खडोपि प्रसिद्धः इत्यर्थः गम्यते। तथा च तत्र एव शब्दः अप्यर्थकः इति। एवञ्च लवणमेव असौ भुङ्क्ते इत्यत्र प्राचुर्यद्योतकः। खड एव प्रसिद्धः इत्यत्र खडोपि प्रसिद्धः इति अभिशब्द अभिबोधकः अभिद्योतकः सङ्गच्छति। एव प्रसिद्धः इत्यादौ अप्यर्थकस्य क्वेव भोक्ष्यसे इत्यादौ असम्भवार्थस्य पूर्वमेव उक्तं। क्वेव भोक्ष्यसे, कुत्र भोजनं करिष्यसे? भोजनमेव न स्यात्। स्थलपरिमितिः तत्र वर्तते, स्थलं नास्ति। अतः भोजनमेव न स्यात्। भोजनस्य असम्भवः एव स्यात् इति असम्भवार्थस्य प्रतीतिः। एवं च असम्भवार्थस्य प्रतीतिः
അവധാരണാർത്ഥസ്യ പ്രതീതിഃ, പ്രാചുര്യാർത്ഥസ്യ പ്രതീതിഃ, അപ്യർത്ഥസ്യ പ്രതീതിഃ. एवं चत्वारः अर्थाः वर्तन्ते. तेषां द्योतकाः एव शब्दः इति. इदानीम् एव शब्दस्य एवं रीत्या अर्थमुक्त्वा तत्र अवधारणविषये त्रयो भेदाः वर्तन्ते इति उच्यते. अवधारणविषये त्रयो भेदाः वर्तन्ते इति. तच्च अवधारणं त्रिविधं. विशेष्यसङ्गदैवकारे अन्ययोगव्यवच्छेदरूपं, विशेषणसङ्गदैवकारे अयोगव्यवच्छेदरूपं, क्रियासङ्गदैवकारे अत्यन्त अयोगव्यवच्छेदरूपं. तत्र तच्च अवधारणं पूर्वमुक्त अवधारणार्थस्य एव अत्र विचारः क्रियते. अवधारणार्थः त्रिविधः इत्युच्यते. कथं त्रिविधः? विशेष्यसङ्गदैवकारः, विशेषणसङ्गदैवकारः, क्रियासङ्गदैवकारः इति अवधारणं त्रिविधं भवति. विशेषेण सङ्गतः एवकारः, विशेषेण युक्तः एवकारः एकः, विशेषणेन सङ्गतः विशेषणसङ्गत एवकारः, विशेषेण युक्तः एवकारः द्वितीयः, क्रियया युक्तः एवकारः, क्रियासङ्गतः एवकारः तृतीयः. एवञ्च विशेष्यसङ्गत एवकारः, विशेषणसङ्गत एवकारः, क्रियासङ्गत एवकारः इति त्रिप्रकारेण अवधारणं दृश्यते. तत्र त्रिष्वपि भेदेषु अर्थभेदः वर्तते, अवधारणभेदः वर्तते. कस्य अवधारणं कर्तव्यं, कस्य अवधारणं वर्तते इत्यत्र भेदः वर्तते इति. प्रथमं तत्र विशेष्यसङ्गदैवकारः. विशेष्यसङ्गदैवकारे अन्ययोगव्यवच्छेदः, अन्ययोगव्यवच्छेदः, अन्यः भिन्नः, अन्येन योगः अन्ययोगः, अन्येन सम्बन्धः तस्य व्यवच्छेदः अभावः. तथा च अन्ययोगव्यवच्छेदः इत्यस्य अन्यसम्बन्ध अभावः इत्यर्थः. अन्ययोगव्यवच्छेदः अन्यसम्बन्ध अभावः. उदाहरणं पश्चात् दृश्यते. द्वितीयं विशेषणसङ्गदैवकारः. विशेषणसङ्गदैवकारे च अयोगव्यवच्छेदरूपम्, अयोगव्यवच्छेदरूपम् अवधारणम्. अयोगव्यवच्छेदं न योगः अयोगः, योग अभावः तस्य व्यवच्छेदः, तस्य अभावः. एवञ्च योग अभावस्य अभावः. योग अत्र उच्यते योग अयोगव्यवच्छेदः, अयोगव्यवच्छेदः न योगः अयोगः, अयोगस्य व्यवच्छेदः अयोगव्यवच्छेदः. न योगः अयोगः इत्युक्तौ तत्र सम्बन्ध अभावः, योग अभावः सम्बन्ध अभावः, तस्य व्यवच्छेदः तस्य अभावः. तथा च योग अभाव अभावः, योगसम्बन्ध अभावः, योग अभाव अभावः, योग अभाव अभावः, सम्बन्ध अभाव अभावः. योग अभाव अभावः सम्बन्ध अभाव अभावः इत्युक्तौ नञ्द्वयं दार्ढ्यं द्योतयति. सम्बन्धः अस्त्येव इति नञ्द्वयं दार्ढ्यं बोधयति इत्यतः सम्बन्धः अस्त्येव इत्यर्थप्रतीतिः. तृतीयं तावत् क्रियासङ्गत एवकारः. क्रियासङ्गत एवकारे अत्यन्त अयोगव्यवच्छेदः, अत्यन्त अयोगव्यवच्छेदः, अयोगव्यवच्छेदः अयोगस्य अभावः,
അത്യന്തം യഹ യോഗഃ തസ്യ വ്യവച്ഛേദഃ തസ്യ അഭാവഃ. അത്യന്ത അയോഗസ്യ അഭാവഃ. തഥാ ച കഥാചിത് യോഗഃ സ്യാത്. അത്യന്ത അയോഗസ്യ അഭാവഃ ഉച്യത്തെ. അത്യന്ത അഭാവസ്യ അയോഗഃ. അതഃ കഥാചിത് കിം സ്യാത്? യോഗഃ സ്യാത്, സംബന്ധഃ സ്യാത് ഇതി കാദാചിത് കഃ യോഗഃ പ്രതീയത്തെ. കാദാചിത് കഃ യോഗഃ തത്ര പ്രതീയത്തെ. ഏവം ത്രിവിധം അവധാരണം ഭവതി. സംബന്ധേന യുക്തഃ വിശേഷേണ യുക്തഃ ഏവകാരः. വിശേഷേണ യുക്തഃ യത്ര ഏവകാരः ഭവതി തത്ര കീദൃശം അവധാരണം? അന്യയോഗവ്യവച്ഛേദരൂപം. അന്യയോഗവ്യവച്ഛേദരൂപം. അന്യയോഗ അഭാവരൂപം. വിശേഷണേന യുക്തഃ ഏവകാരः തത്ര അയോഗവ്യവച്ഛേദഃ. യോഗ അഭാവ അഭാവരൂപം. തൃതീയേതു ക്വാചിത് കഃ യോഗഃ ഇത്യാദി. അത തത്ര ഉദാഹരണാനി ഉച്യന്തെ. വിശേഷ്യേ പാർത്ഥ ഏവ ധനുർധരഃ ഇതി. വിശേഷ്യേ, വിശേഷ്യ ഇത്യസ്യ വിശേഷേണ സംഗത ഏവകാരേ ഇത്യർത്ഥഃ. വിശേഷേണ സംഗതഃ ഏവകാരः യത്ര പ്രയുജ്യത്തെ യത്ര ദൃശ്യത്തെ തത്ര കീദൃശः അർത്ഥः ഉക്തः? അന്യയോഗവ്യവച്ഛേദരൂപः അർത്ഥः. അന്യയോഗവ്യവച്ഛേദः അന്യയോഗസ്യ അഭാവः ഉക്തः. തത്ര ഉദാഹരണം പാർത്ഥ ഏവ ധനുർധരः ഇതി. തത്ര പാർത്ഥഃ ഇതി വിശേഷ്യം, ധനുർധരः ഇതി വിശേഷണം. പാർത്ഥ ഏവ ഇത്യുക്തൗ ഏവകാരः വിശേഷേണ യുക്തः. പാർത്ഥ ഏവ ധനുർധരः ഇത്യുക്തൗ പാർത്ഥഃ ഇതി വിശേഷ്യം, ധനുർധരः ഇതി വിശേഷണം. പാർത്ഥ ഏവ ഇത്യുക്തൗ വിശേഷ്യസംഗതः ഏവകാരः. തത്ര അന്യയോഗവ്യവച്ഛേദः ഇതി ഉക്തം. അന്യയോഗവ്യവച്ഛേദः ഇതി അന്യः കः ഇതി ചേത് വിശേഷ്യാത് അന്യः തഥാ ച പാർത്ഥാത് അന്യः. അന്യയോഗം, അന്യയോഗം ഇത്യത്ര അന്യശബ്ദസ്യ കസ്മാദന്യः ഇത്യാകാംക്ഷായാം വിശേഷ്യാത് അന്യः പാർത്ഥാത് അന്യः തസ്യ അഭാവസ്യ വ്യവച്ഛേദः. പാർത്ഥാദന്യः ധനുർധരः നാസ്തി ഇതി. പാർത്ഥാത് അന്യः ധനുർധരः നാസ്തി ഇതി അന്യയോഗ വ്യവച്ഛേദः. കുത്ര യോഗः? ധനുർധരത്വരൂപേ വിശേഷണേ യോഗः. ധനുർധരത്വരൂപേ വിശേഷണേ യോഗः. തസ്യ യോഗസ്യ വ്യവച്ഛേദः. ധനുർധരത്വരൂപേ വിശേഷണേ അന്യസ്യായः യോഗः തസ്യ വ്യവച്ഛേദः ക്രിയത്തെ, തസ്യ അഭാവः ക്രിയത്തെ. एवञ्च पार्थ एव धनुर्धरः इत्युक्तौ कः अर्थः? अन्यस्मिन् यः यद् धनुर्धरत्वं नास्ति तादृशधनुर्धरत्ववान् पार्थः इति. अन्यस्मिन् पार्थाद् अन्यस्मिन् यद् धनुर्धरत्वं नास्ति तादृशधनुर्धरत्ववान् पार्थः. पार्थः पार्थ पार्थ इव धनुर्धरः नदु अन्येन तुल्यम्. अन्यस्मिन् यादृशं धनुर्धरत्वं तद् अभाव धनुर्धरत्ववान् पार्थः इति. तथा च पार्थ इतर आवृत्ति यद् धनुर्धरत्वं तादृशधनुर्धरत्ववान् पार्थः इति. पार्थेतर आवृत्ति यद् धनुर्धरत्वं यादृशं धनुर्धरत्वं पार्थेतर आवृत्ति पार्थाद् अन्यस्मिन् न वर्तते. पार्थेतर आवृत्ति पार्थाद् इतरस्मिन् अन्यस्मिन् न वर्तते. यादृशं धनुर्धरत्वं पार्थाद् अन्यस्मिन् न वर्तते तादृशधनुर्धरत्ववान् पार्थः इत्यर्थः सिद्ध्यति. धनुर्धरत्ववान् पार्थः इति बोधः.
इति अन्यस्मिन् धनुर्धरत्वसम्बन्धव्यवच्छेदः पार्थात् अन्यस्मिन् धनुर्धरत्वसम्बन्धस्य व्यवच्छेदः पार्थात् अन्यस्मिन् धनुर्धरस्य सम्बन्धः तादृशसम्बन्धस्य व्यवच्छेदः क्रियते। द्वितीयस्य उदाहरणं विशेषणे शङ्खः पाण्डुर एव विशेषणे विशेषणसङ्गदैवकारे इत्यर्थः विशेषणे विशेषणसङ्गदैवकारे यत्र विशेषेण सङ्गतः एवकारः दृश्यते तस्य उदाहरणं शङ्खः पाण्डुर एव इति। तत्र शङ्खः विशेषः पाण्डुर इति विशेषणं पाण्डुर एव इति एवकारः विशेषेण संयुक्तः एवकारः। तत्र कीदृशः अर्थबोधः विशेषणसङ्गतैवकारे अयोगव्यवच्छेदकत्वं योग अभावत्वं योग अभावत्वं तथा जगः अर्थः शङ्खपाण्डुर एव इत्युक्तौ पाण्डुर अभावत्वं शङ्खे वर्तते पाण्डुर अभावत्वं तथा च नीलत्वादि वर्णं कस्य नास्ति शङ्खस्य नास्ति इत्यर्थस्य प्रतीतिः। तत्र दार्ढ्यं पाण्डुरस्य दार्ढ्यं तत्र क्रियते पाण्डुर एव इति विशेषणपदोत्तरं विद्यमानेन एव शब्देन पाण्डुरस्य दार्ढ्यं क्रियते पाण्डुर एव भवति पाण्डुराद् अन्यं न भवति नीलादिकं तत्र न भवति इत्यर्थस्य बोधः। तदेव अत्र उच्यते विशेषणे शङ्खः पाण्डुर एव अयोगः सम्बन्धभावः योगः सम्बन्धः अयोगः योग अभावः सम्बन्धभावः तस्य व्यवच्छेदः तस्य निवृत्तिः तस्य अभावः। एवं द्वाभ्यां निषेधाभ्यां प्रकृतार्थदार्ढ्यबोधनेन अव्यभिचरित पाण्डुरत्ववान् शङ्खः अव्यभिचरित पाण्डुरत्ववान् शङ्खः शङ्खे पाण्डुरत्वम् अव्यभिचरितं तत्र पाण्डुरत्वस्य व्यभिचारः नास्ति इति अव्यभिचरित पाण्डुरत्ववान् शङ्खः शङ्खे पाण्डुरत्वम् अव्यभिचरितं शङ्खे पाण्डुरत्वस्य व्यभिचारः नास्ति इत्यर्थबोधः। अतः तृतीयस्य उदाहरणं क्रियायां नीलं सरोजं भवत्येव अत्यन्तो अतिशयितो अयोगः सम्बन्धाभावः तस्य व्यवच्छेदो अभावः। तथा च कदाचित् नीलत्वगुणवदभिन्नं यद सरोजं तत्कर्तृका सत्तेति बोधः कदाचित् अन्यगुणसंयुक्तम् इत्यपि गम्यते इति अत्यन्त अयोग व्यवच्छेदः। अत्र अत्यन्त अयोग व्यवच्छेदः नीलं सरोजं भवत्येव इत्युच्यते। तथा च सरोजे नीलत्वस्य अत्यन्त अभावव्यवच्छेदः सरोजे नीलत्वस्य अत्यन्ताभावव्यवच्छेदः नीलत्वस्य अत्यन्ताभावः तत्र नास्ति नीलत्वस्य अत्यन्ताभावः तत्र नास्ति इत्युक्तौ कदाचित् सरोजं कथमपि भवेत् नीलवर्णमपि भवेत् कदाचित् तु श्वेतो वा रक्तो वा स्यात् इत्याद्यर्थः सिद्ध्यति। तत्र अवयवर्थः उच्यते अत्यन्तो अतिशयितो योगः अतिशयितो अयोगः अत्यन्तः अयोगः अतिशयितः अयोगः तस्य सम्बन्धः तस्य अभावः अत्यन्त अयोगस्य अभावः अत्यन्तसम्बन्धस्य अभावः अत्यन्तसम्बन्ध अभावस्य अभावः अत्यन्तो
अत्यन्तः अतिशयितः, अत्यन्तः अयोगः, अत्यन्त अयोगः, अत्यन्तं योग अभावः, अतिशयेन योग अभावः, योगाभावः सम्बन्धाभावः, तस्य व्यवच्छेदः, तस्य निषेधः। एवं च नीलं सरोजं भवत्येव इत्युक्तौ भवति इति क्रियया योगः, तदपि वक्तव्यम्। एव शब्दस्य भवति इति क्रियया योगः, तथा च क्रियासङ्गतः एवकारः, तत्र अत्यन्ताभावस्य निषेधः। सरोजस्य नीलवर्णत्वे अत्यन्ताभावः नास्ति, नीलवर्णत्वमपि कदाचित् भवेत्, नीलवर्णत्वमपि कदाचित् भवेत् इत्युक्तौ श्वेतवर्णत्वं वा रक्तवर्णत्वं वा स्यात् इत्याद्यर्थः गम्यते। सत् तत्र नीलवर्णेत सरोजं तत्कर्तृक सत्तेति बोधः। कदाचित् अन्यगुणसंयुक्तं रक्तादिवर्णसंयुक्तम् इति गम्यते। इति अत्यन्त अयोगव्यवच्छेदः, अत्यन्त अयोगस्य अत्यन्तसम्बन्धाभावस्य व्यवच्छेदः। सरोजे नीलवर्णस्य अत्यन्त अभावसम्बन्धः नास्ति इति। एवं च अवधारणस्यैव अत्र प्राधान्येन स्वीकृत्य उदाहरणानि उच्यन्ते। अवधारणत्वं त्रिविधं, विशेषयुक्त एव शब्दः, विशेषेण युक्तः एव शब्दः, क्रियया युक्तः एव शब्दः इति। विशेषेण युक्तस्य एव शब्दस्य कथम् अवधारणं? तत्र अवधारणम् अन्यव्यवच्छेदरूपं पार्थ एव धनुर्धरः इति विशेषेण युक्तः एव शब्दः। तत्र अन्यस्य व्यवच्छेदः, अन्यस्य धनुर्धरत्व व्यवच्छेदः, अन्यस्य धनुर्धरत्व व्यवच्छेदः। द्वितीयं विशेषणेन संयुक्तः एवकारः। तत्र अयोगव्यवच्छेदः, योग अभाव अभावः, अयोगव्यवच्छेदः योग अभाव अभावः। शङ्खः पाण्डुर एव, शङ्खः पाण्डुर एव, तत्र पाण्डुरत्व अभाव अभावः। तत्र दार्ढ्यप्रतिपादनात् पाण्डुरत्वव्यभिचारत्वं कुत्र नास्ति, शङ्खे नास्ति इति बोधः। क्रियायोगे च अत्यन्ताभावस्य व्यवच्छेदः उच्यते, अत्यन्ताभावस्य अभावः उच्यते। अत्यन्ताभावस्य अभावे तु कादाचित्कत्वं भवति। सरोजं नीलं सरोजं भवत्येव इत्युक्तौ कदाचित् नीलं सरोजं भवति इत्यर्थस्य प्रतीतिः। एवं तत्र एवम् उच्यते, अयोगम् अन्ययोगं च अत्यन्त अयोगम् एव च व्यवच्छिनत्ति धर्मस्य एवकारस्त्रिधा मतः इति। एवकारः त्रिधा मतः। कीदृश एवकारः? निर्धारणार्थकः, अवधारणार्थकः एवकारः, एवकारः अवधारणार्थकः एवकारः त्रिधा मतः। कथं त्रिधा मतः? अयोगं धर्मस्य व्यवच्छिनति, धर्मस्य व्यवच्छिनति, सम्बन्धमात्रषष्ठि, धर्मं व्यवच्छिनति इत्यर्थः। कीदृशं धर्मं व्यवच्छिनति? अयोगम् अन्ययोगम् अत्यन्त अयोगम्। अयोगं योग अभावः, अन्ययोगम् अयोगं योगस्य अभाव अभावः, अन्ययोगम् अन्यस्य सम्बन्धः, अत्यन्त अयोगम् अत्यन्त अभावस्य अभावः। तत्र अयोगम् इति प्रथमस्य शङ्खपाण्डुरेव इति उदाहरणम्। अत्र उदाहरणे पदस्य भेदः। अयोगः प्रथममुक्तम्, अयोगः अयोगं व्यवच्छिनति, अयोगं व्यवच्छिनति इत्युक्तौ योगाभावं व्यवच्छिनति,
योगाभाव अभावः तत्र शङ्ख पाण्डुरेव इति उदाहरणम्। अयोगम् अन्ययोगम् अन्ययोगं व्यवच्छिन्नति अन्ययोगं व्यवच्छिन्नति तस्य उदाहरणं पार्थ एव धनुर्धरः इति। अत्यन्तयोगम् अत्यन्तायोगं व्यवच्छिन्नति अत्यन्ताभावं व्यवच्छिन्नति अत्यन्ताभावाभावम् उच्यते तत्र नीलं सरोजं भवत्येव इति उदाहरणम्। तथा च अयोगम् अन्ययोगम् अत्यन्तायोगं च धर्मस्य व्यवच्छिन्नति एव शब्दः तेन एव शब्दः त्रिप्रकारेण भवति त्रिप्रकारेण अवधारणं तत्र भवति इति। एवम् एव शब्दस्य अवधारणम् अर्थम् उक्त्वा एव शब्दस्य एतादृशम् अवधारणम् आलङ्कारिकैः अपि उच्यते। आलङ्कारिकाः अपि अत्र प्रमाणम् आलङ्कारिकाणामपि एषः अभिप्रायः इत्युच्यते। आलङ्कारिका अपि परिसङ्ख्यालङ्कारप्रकरणे प्रमाणान्तरेण प्राप्तस्य वस्तुनः पुनः शब्देन प्रतिपादनं प्रयोजनान्तर अभावात् स्वतुल्य अन्यव्यवच्छेदं गमयति इति उच्यते इति प्रमाणं भवति इति। आलङ्कारिकाः अपि एवं वदन्ति। किं वदन्ति? कुत्र वदति? परिसङ्ख्या अलङ्कारप्रकरणे परिसङ्ख्या अलङ्कारः वक्ष्यामि। तत्र परिसङ्ख्या अलङ्कारप्रकरणे प्रमाणान्तरेण प्राप्तस्यैव वस्तुनः यस्य वस्तुनः प्रमाणान्तरेण प्राप्तिः वर्तते एवं प्रमाणान्तरेण प्राप्तस्य एव वस्तुनः शब्देन पुनः प्रतिपादनं शब्देन पुनरपि प्रतिपादनं क्रियते। प्रतिपादनं वस्तुतः न आवश्यकं प्रमाणान्तरेण सिद्धमेव। एवं प्रमाणान्तरेण सिद्धस्यापि वस्तुनः शब्देन पुनः अपि प्रतिपादनं क्रियते। तत्र अन्यं प्रयोजनं नास्ति पूर्वसिद्ध एव सिद्धस्यैव पदार्थस्य पुनः पुनः प्रतिपादने प्रयोजनं नास्ति। अतः प्रयोजनान्तराभावात् अन्यस्य प्रयोजनस्य अभावात् अन्यं प्रयोजनं प्रयोजनान्तरं प्रयोजनान्तरस्य अभावात् अन्यस्य प्रयोजनस्य अभावात् तुल्य अन्यव्यवच्छेदं गमयति। तुल्य तत्तुल्य यस्य वस्तुनः वर्णनं क्रियते तत्तुल्य अन्यव्यवच्छेदं गमयति। यस्य वस्तुनः अत्र शब्दतः प्रतिपादनं क्रियते तत्तुल्यस्य अन्यवस्तुनः निषेधः उच्यते अन्यवस्तुनः अभावः उच्यते इति आलङ्कारिकैः अपि एवंविधम् अवधारणम् अङ्गीक्रियते इति। तत्र परिसङ्ख्यालङ्कारप्रकरणे इत्युक्तं। तत्र काव्यप्रकाशे परिसङ्ख्यालङ्कारस्य इदं लक्षणं किञ्चित् पृष्टम् अपृष्टं वा कथितं यत् प्रकल्पते तादृक् अन्यव्यपोहाय परिसङ्ख्यातो सा स्मृता इति। किञ्चित् पृष्टम् अपृष्टं वा कथितं यत् प्रकल्पते तादृक् अन्यव्यपोहाय परिसङ्ख्यातो सा स्मृता। किञ्चित् पृष्टं वा अपृष्टं वा प्रश्नः पूर्वं क्रियते तस्य उत्तरं वदति। प्रश्न अभावेपि किञ्चित् कार्यं वदति। पृष्टम् अपृष्टं वा कथितं यद् कथितं तद् तादृक् अन्यव्यपोहाय तादृक् यं वस्तुनम् अधिकृत्य अत्र उच्यते बोधयति तादृक् अन्यवस्तु तस्य व्यपोहाय
തസ്യ നിഷേധായ തസ്യ അഭാവ ബോധനായ യം വസ്തുമധികൃത്യ വർണ്ണനം ക്രിയത്തെ തത്തുല്യസ്യ അന്യസ്യ വസ്തുനഃ അഭാവ ബോധനായ ഭവതി. താദൃശ അലങ്കാരः പരിസംഖ്യാലങ്കാരः ഇത്യുച്യത്തെ. പൃഷ്ടം അപൃഷ്ടം ഇത്യാദ്യുക്തത്വാത് അയം അലങ്കാരः പൃഷ്ടപൂർവः ഭവതി അപൃഷ്ടപൂർവമപി ഭവതി. പൂർവമുക്തം ചോദ്യം ക്രിയത്തെ തസ്യ ഉത്തരത്വേന ഉച്യത്തെ അഥവാ ചോദ്യം വിനാ അപി ഏവം ഉച്യത്തെ. തത്ര വചനം വിനാ അപി സിദ്ധ്യതി. അത് ഉദാഹരണേന സ്പഷ്ടം ഭവിഷ്യതി. വചനം വിനാ അപി സിദ്ധ്യതി. വചനം വിനാ അപി സിദ്ധ്യതി ഇത്യതഃ പുനഃ വചനം വ്യർത്ഥം. പുനഃ വചനം വ്യർത്ഥം ഇത്യതഃ ഏതാദൃശം അന്യത് പദാർത്ഥം നാസ്തി ഇതി അന്യസ്യ പദാർത്ഥസ്യ നിഷേധഃ തസ്യ പ്രയോജനം ഭവതി ഇതി. തത്ര ഉദാഹരണം ഉച്യത്തെ. കാവ്യപ്രകാശ ഏവ ഉദാഹരണം ഉച്യത്തെ. കിമാസേവ്യം പുംസാം സവിധമനവദ്യം ദ്യുസരിത കിമേകാന്തേ ധ്യേയം ചരണയുഗളം കൗസ്തുഭഭൃത കിമാരാധ്യം പുണ്യം കിമഭിലഷണീയം ച കരുണ യദാസക്ത്യാ ചേതോ നിരവധി വിമുക്തൈ പ്രഭവതി. കിമാസേവ്യം പുംസാം സവിധമനവദ്യം ദ്യുസരിത. ഇതം പൃഷ്ടപൂർവം ഭവതി. സമ്പൂർണ്ണം എന്ന് വെച്ചത് ഇതം പൃഷ്ടപൂർവം ഭവതി. തത്ര വ്യംഗ്യമേവ ഭവതി നതു വാച്യം. പൃഷ്ടപൂർവസ്യ വ്യംഗ്യസ്യ ഉദാഹരണമിതം ഭവതി. കഥം പൃഷ്ടപൂർവം ഭവതി? കിമാസേവ്യം പുംസാം ഇതി പ്രശ്നഃ. പുംസാം കിമാസേവ്യം. തദാ ഉത്തരം പഠതി സവിധം അനവദ്യം ദ്യുസരിതഃ. ദ്യുസരിതഃ ഗംഗായാः അനവദ്യം സവിധം നിർമ്മലം സവിധം ആസേവ്യം ഇതി. കിമാസേവ്യം ഇതി പ്രശ്നെ സമാധാനം ഉക്തം. ദ്യുസരിതഃ നിർമ്മലം സവിധം തീരം തടം ഗംഗാതീരം ആസേവ്യം ഇതി. തദനന്തരം കിം ഏകാന്തേ ധ്യേയം ഇതി പ്രശ്നഃ. തത്ര ഉക്തം കൗസ്തുഭഭൃതഃ ചരണയുഗളം ഇതി. തत्रापि പ്രശ്നः വർത്തते. കൗസ്തുഭഭൃതഃ ചരണയുഗളം ഇതി ഉത്തരമപി വർത്തते. തത്ര കഥം പരിസംഖ്യ ഇതി ചേത് അന്തേജ ഉച്യത്തെ യദാസക്ത്യാ ചേതോ നിരവധി വിമുക്തൈ പ്രഭവതി ഇതി. ഏതേഷു ആസക്തിഃ യസ്യ വർത്തते തസ്യ നിരവധി വിമുക്തൈ പ്രഭവതി ഇതി. മുക്ത്യർത്ഥം പ്രഭവതി തസ്യ മുക്തിഃ ജായത്തെ. തഥാ ച മുക്ത്യർത്ഥം ഗംഗാതീരസേവ വിഷ്ണോः പാദകമലസേവ ഇത്യാദികം പ്രത്യേകം വചനം വിനാ പുരാണാദൗ പ്രസിദ്ധഃ. വിഷ്ണോः ചരണകമലസേവ ഗംഗാതീരസേവ ഇത്യാദികം മുക്ത്യർത്ഥം പ്രഭവതി മുക്തി പ്രഭവതി മുക്ത്യർത്ഥം ഭവതി ഇത്യേതത് പൂർവമേവ പുരാണാദൗ പ്രസിദ്ധഃ. അതः അത്ര ചോദ്യസ്യ ആവശ്യകത നാസ്തി ഉത്തരസ്യാപി ആവശ്യകത നാസ്തി. പുനഃ പ്രതിപാദ്യത്തെ. പൂർവമേവ സിദ്ധം കാര്യം പുനഃ പ്രതിപാദ്യത്തെ. പുനഃ ചോദ്യരൂപേണ ഉത്തരരൂപേണ ച പ്രതിപാദ്യത്തെ ഇതി പരിസംഖ്യാലങ്കാരസ്യ ഉത്തരം പരിസംഖ്യാലങ്കാരസ്യ ലക്ഷണം ഭവതി ഇതി. തസ്യ കിം പ്രയോജനം? താദൃഗ ഗംഗാതട സേവ മുക്തൈ അലം മുക്തൈ പ്രഭവതി ഇത്യുക്തൗ ഗംഗൈതര നദീസേവ നദീതടസേവ മുക്തൈ ന പ്രഭവതി ഇതി തസ്യ അഭാവ ബോധകത്വം. ഏവം ഉത്തരത്രാപി കൗസ്തുഭവൃതഃ ചരണയുഗളം മുക്തൈ അലം അഥവാ മുക്തൈ പ്രഭവതി ഇത്യുക്തൗ തദിതര ദേവതാ സേവ തദിതര ദേവതാ പൂജനം
मुक्ते न प्रभवति इति अभावबोधकत्वम्। एवं च अत्र परिसंख्या अलङ्कारेण अत्र किं सिद्ध्यति? अत्र उक्त गङ्गातीरसेवा, विष्णोः चरणकमलपूजा इत्यादिकं मुक्त्यै पर्याप्तमिति पूर्वमेव सिद्धं। पुनः तद् उच्यते, तस्य प्रयोजनं नास्ति। अतः कीदृशं प्रयोजनं वर्तते? इतरस्य तादृशस्य इतरस्य अभावबोधकत्वं प्रयोजनं। तादृशस्य इतरस्य अभावबोधकत्वं गङ्गा इतरनद्याः तटसेवा न विमुक्त्यै, विष्णोः इतरस्य देवस्य पादकमलपूजा न विमुक्त्यै समर्थम् इत्यादि इतर अपोहाय इतरनिषेधाय प्रभवति इति पूर्वोक्तः अर्थः। यः अर्थः वैयाकरणैः उक्तः तादृश अर्थः कुत्रापि स्वीकृतम् आलङ्कारिकैः अस्मिन् प्रकरणे स्वीकृतम् इति। आलङ्कारिका अपि परिसंख्यालङ्कारप्रकरणे प्रमाणान्तरेण प्राप्तस्यैव वस्तुनः पुनः शब्देन प्रतिपादनं प्रयोजनान्तरभावात् स्वतुल्य अन्यव्यवच्छेदं गमयति इत्युक्तम्। भागवतेऽपि लोके व्यवाय आमिषमद्यसेवा नित्यास्तु जन्तोर्नहि तत्र चोदना व्यवस्थितिस्तेषु विवाहयज्ञसुराग्रहैरासु निवृत्तिरिष्टा इति। एतत् भागवतेऽपि उक्तं वर्तते इति। किम् उक्तं वर्तते? प्रकारान्तरेण सिद्धस्य पुनः प्रापणमुच्यते। प्रकारान्तरेण सिद्धस्य पुनः शब्देन प्रतिपादनम् उच्यते। आलङ्कारिकैः यद् उक्तं तद्वत् अत्रापि भागवतेऽपि पूर्वोक्तोदाहरणवत् किमासेव्यं पुंसाम् इत्यादौ यदुक्तं तद्वत् उदाहरणं भागवतेऽपि वर्तते इति। लोके व्यवाय आमिषमद्यसेवा नित्यास्तु जन्तोर्नहि तत्र चोदना। लोके व्यवायं मैथुनं, आमिषं मत्स्य मांसादि, मद्यं तेषां सेवा तेषाम् उपयोगः नित्यास्तु नित्यशब्दस्य रागतः प्राप्तः इत्येव अर्थः, न तु नित्यानित्यविचारः। तत्र नित्यशब्दस्य रागतः प्राप्तः। जन्तोः प्राणिमात्रस्य जीविमात्रस्य मनुष्याणाम् इत्यस्तु। तथा च जन्तोः जीविमात्रस्य प्राणिमात्रस्य मनुष्यस्य पुरुषस्य लोके तावत् व्यवायः स्त्रीसेवा, मैथुनम्, आमिषं मत्स्यमांसादीनां भक्षणं, मद्यपानम् इत्यादयः रागतः प्राप्ताः नित्याः भवन्ति। रागतः प्राप्ताः भवन्ति। अतः तत्र चोदना नास्ति। चोदना इत्यस्य विधिरित्यर्थः। अतः तत्र विधिः नास्ति। रागतः प्राप्तः सर्वेषां कर्तुं शक्यम्। अतः तत्र अशक्यत्व अभावात् तत्र किं नास्ति? विधिः नास्ति, चोदना नास्ति। एवं तर्हि यदि चोदना तत्र नास्ति तर्हि तत्र किमुच्यते? मैथुनविषये चोदना नास्ति। एवं चोदना नास्ति तर्हि ऋतौ भार्याम् उपेयात् इति वचनं किमर्थम्? ऋतौ भार्याम् उपेयात् इत्युच्यते। ऋतुकाले भार्याम् उपेयात् इति। तस्य वचनस्य
किं प्रयोजनम् इत्याशङ्का। विधिः नास्ति, भार्यामुपेयात् इति विधिः, परन्तु तत्र विधिः न आवश्यकः, रागतः प्राप्तः इत्यतः। किमर्थं पुनः ऋतौ भार्यामुपेयात् इत्युच्यते इति तर्हि तद् नियमार्थं भवति। परिसंख्या इत्युच्यते, नियमोऽपि उच्यते, पश्चात् स्पष्टं भविष्यति परिसंख्या किं, नियमः कः इत्यादि। अत्र नियमार्थं भविष्यति, नियमार्थं भविष्यति। तदेव उत्तरार्थेन उच्यते व्यवस्थितिः तेषु, तेषु व्यवस्थितिः क्रियते, तेषु नियमः क्रियते, तेषु व्यवस्थितिः क्रियते, नियमः क्रियते। तेषु इत्यस्य व्यवायामिषमद्यसेवादिषु व्यवस्थितिः क्रियते, नियमः क्रियते। कुत्र नियमः क्रियते? विवाह यज्ञ सुराग्रह, यज्ञ सुराग्रहैः, विवाह यज्ञ सुराग्रहैः व्यवस्था क्रियते, व्यवस्थितिः क्रियते। आसु व्यवस्थितिः, अन्त्यभागः आसु निवृत्तिः इष्टा। वस्तुतः आसु निवृत्तिः इष्टा। प्रथमं सम्पूर्णं पठामि, तदनन्तरमेव उदाहरणं वक्ष्यामि। उदाहरणं विना वचने अर्थबोधो न स्यात्। अतः प्रथमं सम्पूर्णं वाचयित्वा तदनन्तरम् उदाहरणं वक्ष्यामि। लोके व्यवाय आमिषमद्यसेवा नित्यास्तु जन्तोर्न हि तत्र चोदना। व्यवस्थितिस्तेषु, तेषु व्यवस्थितिः नियमः क्रियते। विवाह यज्ञ सुराग्रहैः आसु निवृत्तिः इष्टा। तस्य अर्थः आसु इतरेषु इति निवृत्तिः इष्टा। व्यवायः मैथुनम्, आमिषं मत्स्यमांसादि, मद्यं एतेषां सेवाः जन्तोः प्राणिमात्रस्य नित्या रागतः प्राप्ताः। अतस्तत्र चोदना विधिः नास्ति। नन्वेवं ऋतौ भार्यामुपेयात् कुतशेषं भक्षयेत् सौत्रामण्यां सुराग्रहान् गृह्णाति इत्येतेषां वैयर्थ्यं। भार्यां विवाहितां तत्राह व्यवस्थितिः इति। तेषु पुनः प्रापणम् इत्यर्थेषु पुनः प्रापणम् इत्यर्थः। नियमस्य अन्यनिवृत्तिफलकत्वादाः आसु निवृत्तिरिष्टा अन्येषु इति शेषः। तदुक्तं तत्र अस्तु। इदानीम् एवं वचनानि तत्र वैदिकानि वचनानि वर्तन्ते। एवञ्च पूर्वं भागवतस्य अयमर्थः व्यवायः मैथुनम्, आमिषं मत्स्यमांसादि भक्षणं, मद्यसेवा इत्यादिकं जन्तोः प्राणिमात्रस्य पुरुषस्य लोकतः सिद्धा, लोकतः प्राप्ता, लोके रागतः प्राप्ता। तत्र चोदना नास्ति, तत्र नियमः नास्ति, नियमः न आवश्यकः। एवं नियमः न आवश्यकः तर्हि किमर्थं ऋतौ भार्यामुपेयात् इत्यादि उदाहरणानि अत्र वक्ष्यन्ते इति चेत् तत्र उक्तं व्यवस्थितिः तेषु इति। तेषु व्यवस्थितिः क्रियते, तेषु नियमः क्रियते। ऋतौ भार्यामुपेयात् इत्यादौ नियमः क्रियते। एवं नियमः कीदृशः इति पश्चात् वक्ष्यामि। नियमः क्रियते। अन्य कथं नियमः? विवाह यज्ञ सुराग्रहैः, विवाह यज्ञ सुराग्रहैः। विवाहितां ऋतौ उपेयात्,
പുനഃ യജ്ഞശിഷ്ടം അഥവാ ഹുതശേഷം ഭക്ഷയേത്. തത് ദ്വിതീയം വിവാഹ യജ്ഞ ഹുതശേഷം ഭക്ഷയേത് ഇതി യജ്ഞം. പുനഃ സുരാഗ്രഹം സൗത്രാമണ്യാം സുരാഗ്രഹാൻ ഗൃഹ്ണാതി സുരാഗ്രഹാൻ ഗൃഹ്ണാതി. സുര മദ്യം, സുരാഗ്രഹ പാത്രം, യാഗേ ഉപയുജ്യമാനം പാത്രം ഗ്രഹശബ്ദേന ഉച്യത്തെ. തഥാ ച സുരാഗ്രഹ സുരാപാത്രം ഗൃഹ്ണാതി ഇത്യേതത് അത്ര ലേട്ട് ലഡ്വദേവ ഭവതി. തഥാ ച സുരാഗ്രഹം സുരാപാത്രം ഗൃഹ്ണാതി ഇത്യുച്യത്തെ. एवं च तत्र वेदे विधिः क्रियते. कीदृशः विधिः? भार्यामुपेयात् इति विधिः, हुतशेषं भक्षयेत् इति विधिः, तद्वत् सुराग्रहान् गृह्णाति इति विधिः. सर्वत्रापि विधिः क्रियते. लोकतः सिद्धम्, अतः तत्र विधिः न आवश्यकः इति च इदानीम् उक्तम्. अत्र उदाहरणत्रये अपि तत्र वाक्यं वर्तते. तत्र नियमः उच्यते. नियमः न आवश्यकः, जन्तोः स्वभावतः प्राप्तः, रागतः प्राप्तः इति च उक्तम्. एवं तर्हि नियमः वचनं किमर्थं? नियमः इति न उच्यते, वचनं किमर्थम् इति चेत् वचनं किमर्थं भवति? व्यवस्थितिः नियमः, नियमार्थं वचनं भवति. वचनं न विध्यर्थं तत्र, अपि तु नियमार्थमेव वचनं भवति. नियमार्थं वचनम् इत्युक्तौ ऋतौ भार्यामुपेयात् इत्युक्तौ त्रिप्रकारेण तत्र नियमः. ऋतौ भार्याम् उपेयादेव इति नियमः. अवश्यम् उपेयादेव. द्वितीयः ऋतौ एव भार्याम् उपेयात्. तृतीयनियमः भार्यामेव उपेयात् इति त्रिविधः नियमः. ऋतौ भार्याम् उपेयादेव, ऋतौ भार्यामेव उपेयात्, ऋतावेव भार्याम् उपेयात् इति त्रिविधः नियमः. नियमस्य प्रयोजनं किम् इति चेत्, नियमस्य प्रयोजनं किम्? आसु निवृत्तिरिष्टा, आसु इतरासु निवृत्तिः इष्टा, आसु इतरासु निवृत्तिः इष्टा. तथा च भार्य इतर अन्य स्त्री तस्यां प्राप्तिः निषिध्यते. ऋतौ भार्याम् उपेयात्, भार्यामेव उपेयात्, अतः अन्यां प्राप्तिः न कर्तव्या इति तत्र इतरासु निवृत्तिः इष्टा. द्वितीयं हुतशेषं भक्षयेत्. अस्य किं प्रयोजनम् इति चेत् तत्रापि नियम एव उच्यते, न तु विधिः. मत्स्यमांसादि भक्षणं रागतः प्राप्तं. तथा च हुतशेषं भक्षयेत् इत्यत्र हुतशेषं मांसं भक्षयेत् इत्येव अर्थः. हुतशेषं मांसं भक्षयेत्. मांसभक्षणम् यदि रागतः प्राप्तं तर्हि अस्य वचनस्य प्रयोजनं नास्ति. अतः अनेन वचनेनापि किं क्रियते? नियममेव क्रियते. कीदृशः नियमः? हुतशेषमेव मांसं भक्षयेत्. हुतशेषमेव यागे हुतशेषमेव मांसं भक्षयेत्. अन्यस्मिन् समये मांसं न भक्षयेत् इति अन्यत्र किं क्रियते? निषेध एव क्रियते. तद्वदेव सौत्रामण्यां सुराग्रहान् गृह्णाति. सौत्रामणि इति यागस्य संज्ञा. सौत्रामणियागे एव
സുരാഗ്രഹാൻ ഗൃഹാതി. സൗത്രാമണയാഗേ ഏവ സുരാപാനം കുര്യാത്. അന്യത്ര യസ്മിൻ കസ്മിന്നപി സമയേ സുരാപാനം ന കുര്യാത് ഇതി നിയമ ഏവ തത്ര ഉച്യത്തെ. തഥാ ച ഉക്തേ ഭാഗവതശ്ലോകേ നിയമ ഏവ ഉച്യത്തെ നതു വിധിഃ ഇതി. അത നിയമഃ പരിസംഖ്യ ഇത്യാദീനാം അർത്ഥഃ ഉച്യത്തെ.